यण् सन्धि प्रणमामि प्लस अहं प्रणमाम्यहम् इति प्लस अभि इत्यभि सुधी प्लस उपास्यः सुद्युपास्यः ददामि प्लस अहं ददाम्यहम् इति प्लस आदि इत्यादि नदी प्लस अत्र नद्यत्र वदामि प्लस अहं वदाम्यहम् प्रति प्लस एकं प्रत्येकम् इति प्लस अत्र इत्यत्र नास्ति प्लस असाध्यं नास्त्यसाध्यं मधु प्लस अत्र मध्वत्र अनु प्लस अयम् अन्वयं साधु प्लस इदं साध्विदं मधु प्लस अरिः मध्वरिः.